संस्कृतभारत्याः विद्वत्परिषदि आयोजित व्याख्यानमालायाः अद्यतन व्याख्यानमालायाः आरम्भं कुर्मः। प्रप्रथमं ध्येयमन्त्रं पठामि। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। धन्यवादः। सर्वेभ्यो स्वागतम्। अद्यतन व्याख्याता अस्ति 30 वर्षेभ्यः संस्कृतभारत्याः कार्यकर्ता सीतम्मा मुत्तय्ययोः पुत्रः मन्धनि इति पवित्रग्रामे जातः केन्द्रीय विश्वविद्यालयतः निवृत्त अध्यापकः जातीय उत्तम उपाध्याय पदं भारत राष्ट्रपति श्री प्रणब मुखर्जी द्वारा प्राप्तवन्तः तिरुमल तिरुपति ब्रह्मोत्सव कार्यक्रमस्य व्याख्याता अनेकेषु अष्टशतसहस्रावधानेषु पृच्छकः संस्कृत तेलुगु आंग्ल माध्यमेषु पद्य गद्य च लेखकः विद्वत्परिषदः संस्कृतभारत्याः विद्वत्परिषदः संयोजकः ब्रह्मश्री रंगी सत्यनारायण वर्यः। वयं सर्वे मिलित्वा महोदयं तस्य व्याख्यानस्य आरम्भं करोतु इति प्रार्थयित्वा आह्वयामः। महोदय स्वस्य व्याख्यानस्य आरम्भं करोतु। धन्यवादः। नमांसि। श्रीकान्तः मातुलो यस्य जननी सर्वमङ्गला जनकः शङ्करश्चैव तं वन्दे कुञ्जराननम्। विघ्नेश्वरं कुञ्जराननं प्रणम्य अद्य स्तोत्रकाव्य साहित्यमधिकृत्य अस्यां व्याख्यानमालायां किञ्चित् वक्तुमुत्सहे। स्तोत्राणि वयं सर्वे जानीमः स्तुतिपरकाः एव भवन्ति। कमपि दैवम् अधिकृत्य देवीम् अधिकृत्य वा भविष्यन्ति। त्रिप्रकारकाणि वर्तन्ते। देवी स्तोत्राणि, पुरुषदेवता स्तोत्राणि एवं प्रकीर्णानि च अन्यान्यपि भवन्ति। तत्र पुनः स्त्री देवी स्तोत्रेषु पृथक् पृथक् भवन्ति। यथा महालक्ष्म्याः रमायाः स्तोत्राणि एवं सर्वमङ्गलायाः पार्वत्याः स्तोत्राणि, वाग्देव्याः सरस्वत्याः स्तोत्राणि, अन्यासां स्त्रीदेवतानां तत्र स्तोत्राणि भवितुमर्हन्ति। एवमेव पुरुषस्तोत्रेष्वपि विघ्नेश्वर, श्रीकृष्ण, श्रीराम, हनुमत्, षण्मुख, शङ्कर, विष्णु, ब्रह्मादीनां स्तोत्राण्यपि तत्र भवितुमर्हन्ति। नारदस्य स्तोत्रमपि विद्यते। महाभारते तु कुन्तीकृतस्तवानि विद्यन्ते, तत्र स्तोत्राणि विद्यन्ते। अनेकैः तत्र स्तोत्रं कृतं। यदा नृसिंहावतारः जातः, नृसिंहस्य आविर्भावः जातः, तदा हिरण्यकशिपोः वधानन्तरं
सर्वे च देवाः तत्र ऋषयः सिद्धाः गन्धर्वाः पन्नगाः किंपुरुषाः सर्वे च विष्णुं स्तुवन्ति। एवं स्तोत्राणि बहुप्रकारकाणि भवन्ति। अत्र मत्सविधे एकं पुस्तकं विद्यते, अहं दर्शयितुम् इच्छामि। एतत् पुस्तकस्य अस्य पुस्तकस्य संग्रहीतारौ संकलनकर्तारौ इति वक्तुं शक्यते। श्रीमती चेरुवु लक्ष्मी ब्रह्मश्री चेरुवु काशी विश्वनाथं महोदयः च। एभिः श्रीमन्नारायणि नमोस्तुते इति नाम्ना श्रियाः महालक्ष्म्याः स्तुतिमञ्जरी ग्रथिता, सम्पादिता अथवा संगृहीता। तत्र अनेकानि श्लोकानि सन्ति। भारतात् बहिः अपि ये महालक्ष्म्याः यानि मन्दिराणि सन्ति तत्र मन्दिरस्य वैशिष्ट्यं, तस्याः देव्याः स्तोत्राणि च तत्र विराजन्ते। माकीं 500 स्तोत्राणि सन्ति इत्यहं भावये। श्रीसूक्त भाष्य व्याख्यान विवरणम् आदौ तत्र दत्तं। बहुभिः पंडितैः सामवेदं षण्मुखशर्मादिभिः महोदयैः तत्र पूर्वपीठिका अपि तत्र रचिता वर्तते अस्य पुस्तकस्य। अत्र तु ऋग्वेदान्तर्गत सौभाग्यलक्ष्मी उपनिषदपि विद्यते। बीजयुक्त श्रीसूक्तं, महालक्ष्मी यन्त्रोद्धारक्रमं, सौभाग्यलक्ष्मी, लक्ष्मी हृदयम् अथर्वणवेदान्तर्गतं, श्रीलक्ष्मीसूक्तं पुराणान्तर्गतं, श्रीलक्ष्मी कवचं शुकं प्रति ब्रह्मप्रोक्तं स्तोत्रम्, एवं कनकधारा स्तोत्रं वयं सर्वे जानीमः, आदिशंकराचार्येण जगद्गुरुणा कृतं स्तोत्रं कनकधारा स्तोत्रम्। एवं श्रीलक्ष्मी स्तोत्रं श्री अगस्त्य महर्षिणा कृतम्। एवं श्री अष्टलक्ष्मी स्तोत्रं श्रीनिवास राघवाचार्य कृतं। सुवर्णमालिनी स्तोत्रम्। अत्र स्तोत्राणि पुराणेभ्यः वेदेभ्यः अन्यत्र लोकभाषायां यैः पंडितैः कृतानि स्तोत्राणि सन्ति, तानि अपि अत्र स्थापितानि। श्री लक्ष्मी सर्वमंगलस्तोत्रं देवकृतं, श्री लक्ष्म्याः आर्यावृत्तस्तोत्रं श्री वादिराज यतीन्द्रकृतं, श्री शगुणदर्पणस्तोत्रं श्री वादिराज यतीन्द्रकृतं, श्री लक्ष्मी अष्टकं श्री लक्ष्मी अष्टकस्तोत्रं, श्री स्तोत्रं श्रीमान् संपन्मुडुम्बै यशोदा रंगकृष्णमाचार्य दंपती कृतं, श्री रमा स्तोत्रं श्री अडवि विष्णुतीर्थ कृतं, एवं श्री रमा स्तोत्रं श्री हृलिगी श्रिया श्रियदुपत्याचार्य कृतं, श्री महालक्ष्मी अष्टचत्वारिंशन्नाम स्तोत्रं श्री अगस्त्य महर्षि कृतं, श्री महालक्ष्मी स्तोत्रं पराशर महर्षि कृतं, आर्या स्तोत्रं श्रीमान् पय्यंवाडि चेट्लूरु सुंदरगोपालाचार्य वर्यैः कृतं, श्री महालक्ष्मी स्तोत्रं पराशर महर्षिभिः कृतं, श्री महालक्ष्मी पूजा ध्यान स्तोत्रं इंद्र कृतं, श्री अष्टलक्ष्मी देवी स्तोत्रं श्री शिले नारायण कृतं, श्री लक्ष्मी स्तोत्रम् अज्ञात कवि कृतं, श्री लक्ष्मी स्तोत्रम् इदमपि अज्ञान कवि कृतमेव, श्री घटिकाद्रि योगलक्ष्मी स्तोत्रं श्रीमान् मदद्दंकी तिरुमल वेंकट ताताचार्य कृतं, श्री वेंकटेश महिषी महालक्ष्मी स्तोत्रम् अज्ञात कवि कृतमेव, अंबुजवल्ली स्तोत्रम् आचार्य श्रीमान् वी कण्णन् महोदयेन कृतं, श्री लक्ष्मी हृदय स्तोत्रम् अज्ञात कवि कृतं, श्री लक्ष्मी स्तुतिः श्री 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 गणपति सच्चिदानंद स्वामिभिः ग्रथितं, श्री हरिप्रिया स्तुतिः अज्ञात कवि कृतं, श्री स्तुतिः श्री वेदांत देशिकाचार्य कृतं, श्री स्तुतिः विष्णुपुराणान्तर्गत इंद्र कृतं, नारायणी स्तुतिः मार्कंडेय पुराणान्तर्गतं, श्री महालक्ष्मी स्तुतिः ब्रह्मांड पुराणान्तर्गतं, श्री महालक्ष्मी स्तुतिः पराशर महर्षि कृतं, श्री सिंहगिरिनाथ सहित सिंहवल्ली तायार स्तुतिः श्रीमान् शेषभट्ट रामप्प कृतं, भद्रलक्ष्मी स्तुतिः श्रीमान् श्रीमत् तिरुमल गुदिमेळ श्रीमन् नारायणाचार्य कृतं। एवं अत्र माकीं 88 स्तोत्राणि सन्ति। पुस्तकस्य पुटसंख्या अस्ति
350 पुटाः तत्र सन्ति। अस्मिन् केवलं महालक्ष्म्याः स्तोत्राण्येव सन्ति। लक्ष्म्याः स्तोत्राणि एव अत्र ग्रथितानि। ब्रह्मश्री चेरुवु काशीनाथं महोदयैः तेषां अड्रेस् वर्तते हाउस नंबर 19-108/1 रवितेज अपार्टमेंट्स गौतम नगर मल्काज्गिरी हैदराबाद 47 पिन कोड इति। तेषां फोन नंबर तु अत्र नास्ति मत्सविधे। यस्मिन् दिने मया क्रीतम् एतत् पुस्तकं तैः महोदयैः तत्र गुरुदक्षिणापि समर्पिता। तस्मिन् समये तैः उपायनरूपेण पुस्तकं मत्कृते तैः दत्तं। तस्मात् पुस्तकात् यानि स्तोत्राणि सन्ति तेषां स्तोत्राणां चर्चा अग्रे वयम् आगामि व्याख्यानमालायां संदर्भे कुर्मः। किन्तु इदानीं श्री गणेशं विहाय आदौ पूज्यो गणाधिपः इति उच्यते खलु। गणेशस्य स्तोत्रैः अद्य वयम् आरम्भं कुर्मः। श्री गणेशस्तोत्रावली अपि बृहत् वर्तते, स्तोत्रावलिः बृहती वर्तते। तत्र गणेशस्तोत्रावल्यां श्री गणेशवन्दनं, श्री गणेश प्रातस्मरणं, गणेश सुप्रभातस्तुतिः, श्री गणनायक अष्टकं, श्री गणेश पंचरत्नस्तोत्रं, श्री गणेश नामाष्टकस्तोत्रं, श्री संकटनाशन गणेश स्तोत्रं, श्री विघ्नेश्वर षोडशनाम स्तोत्रं वयं सर्वे जानीमः। सिनीवाल्यां यदा यादृष्टेन्दु सिनीवाली इति, सिनीवाली नाम पूर्णिमान्तमासस्य तृतीये दिने सायंकाले यदा चंद्रोदयः भवति तस्मिन् दिने संकटहर चतुर्थी इति अस्माभिः समाचर्यते। संकष्टचतुर्थ्याः समाचरणदिने अस्य स्तोत्रस्य महिमा दृश्यते। एवं श्री विघ्नेश्वर षोडशनाम स्तोत्रं, तत्र भगवतः नामानि बहूनि सन्ति, तेषु षोडशनामस्तोत्रमपि अन्यतमं। विघ्नेश्वर षोडशनामावलिः, श्री विनायक एकविंशतिनामावलिः, श्री विघ्नेश्वर अष्टोत्तरशतनाम स्तोत्रम, श्री विघ्नेश्वर अष्टोत्तर शतनामावलिः, श्री विनायक दूर्वार युग्म पूजा, श्री गणेश भुजंग स्तोत्रम। एतदपि अत्र वक्तव्यं, यानि स्तोत्राणि सन्ति तेषु एकैकस्य भगवतः स्तोत्रस्य बहूनि स्तोत्राणि सन्ति इति पूर्वमेव उक्तं। तत्र छन्दांसि बहूनि सन्ति। छन्दशास्त्रानुसारम् अनेकेषु वृत्तेषु ग्रथितानि तत्र स्तोत्राणि दृश्यन्ते। अत्र गणेशस्य स्तोत्रेष्वपि तदस्माभिः द्रष्टुं शक्यते। तत्पश्चात् श्री संतान गणपति स्तोत्रं, श्री गणेश कवचं, श्री गणपति गकार अष्टोत्तर शतनाम स्तोत्रम्। अत्र अष्टोत्तर शतनामानि गकारेणैव आरब्धानि। गकार पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारस्यान्त्यरूपं, बिन्दुरुत्तररूपं, नादसन्धानं, संहिता संधिः, सैषा गणेश विद्या इति अथर्वशीर्षस्य गणेश उपनिषदि अयं मन्त्रः दृश्यते। गकार अष्टोत्तर शतनाम स्तोत्रं, गकार अष्टोत्तर शतनाम अवली अपि अस्ति अत्रैव। श्री एकदंत शरणागति स्तोत्रं, गणेशं वयं जानीमः, सः एकदंत इति विख्यातः। एकदंत शरणागति स्तोत्रं, श्री गणेश दंडकं, श्री गणपति स्तोत्रं, श्री लक्ष्मी गणपति स्तोत्रं, श्री गणाधिप स्तोत्रं, सर्वविघ्न विनाशन स्तोत्रं, श्री गणेश महिम्न स्तोत्रं। महिम्नं तु वयं सर्वे जानीमः, परम पुरुषः विद्वान्, सः तस्य नाम महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुति ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः इति तत् पुष्पदन्तः। पुष्पदन्तेन यक्षेण तत्र शिवस्तोत्रं तत्र कृतं। तस्य शिवस्तोत्रस्य शिव तत् किमुच्यते, महिम्नस्तोत्रं, शिवमहिम्नस्तोत्रम् इति पुष्पदन्तेन रचितं। तस्य पृष्ठतः एका कथा विद्यते। प्रत्यहं कुबेरस्य पूजामन्दिरे पुष्पदन्तः पुष्पाणि चित्वा आनयति स्म। प्रत्यहं पुष्पाणि आनेतुं सः भूलोकमेत्य भूलोके कस्यचित् राज्ञः उद्याने तत्र स्थितानि पुष्पाणि अवचित्य तान् सर्वान् नीत्वा गच्छति स्म।
तत्र उद्यानपालाः सर्वे प्रातः स्वराज्ञः कृते यदा पुष्पाणि चेतुं गताः तत्र पुष्पाणि न दृश्यन्ते। ते चिन्तिताः सन्ति, अरे किमुत्तरं दातव्यम् अद्य राज्ञे, यतोहि अस्माकम् उद्याने पुष्पाणि आसन् इदानीं न दृश्यन्ते। कोऽपि चोरः पुष्पाणां चौर्यमकरोत् इति तैः विचिन्त्य अन्यस्मिन् दिने तत्रैव स्थित्वा तं ग्रहीतुं निग्रहीतुं तत्र स्थिताः सर्वे राजपुरुषाः। किन्तु पुष्पदन्तः यक्षः खलु, सः पादरजः तत्र पादस्य लेपनं विधाय सः तत्र आगत्य गुप्तरूपेण, न कोऽपि द्रष्टुं शक्नोति, गुप्तरूपेण तत्र समागत्य तस्मिन् उद्याने पुष्पाणि अवचित्य कुबेरस्य नगरं प्रति याति स्म। कुबेराय पुष्पाणि तत्र पूजार्थं समर्पयति स्म। तदेव तस्य उद्योगः, स एव तस्य उद्योगः। तदा प्रत्यहं तत्र उद्यानपालाः पश्यन्ति, कोऽपि न आगच्छति, किन्तु पुष्पाणि रात्रौ दृश्यन्ते, प्रातःकाले पुष्पाणि न दृश्यन्ते। चोरः कथमाय आगच्छति, कः चोरः अयं गृहीतव्यः निगृहीतव्यः इति ते सर्वे चिन्तिताः, राजानमपि कथितवन्तः। तदा तस्य राजपुरोहितेन उक्तं, यः तत्र आगच्छति सः अवश्यं भगवद्भक्तः एव भवितुमर्हति। एकं कार्यं कुर्वन्तु, यूयं सर्वे शिवनिर्माल्यम्, अस्माभिः शिवमहान्यास समये अपि उच्यते पूर्वनिर्माल्यं विश्रस्य इति। पूर्वनिर्माल्यं यद् विद्यते तत् निर्माल्यम् एकवारम् उपयुक्तं पुष्पनिचयं तत् सर्वम् आनीय तत्र प्रक्षिपन्तु, यः तान् पादैः स्पृशति तस्य महिमा लुप्यते इति राजपुरोहितेन उक्तं। तदा ते तथैव कृतवन्तः। उद्यानपालाः ईश्वरस्य शिवस्य निर्माल्यम् आनीय तत्र प्रक्षेपितवन्तः। अज्ञात्वा पुष्पदन्तः अस्मिन् दिने अपि रात्रौ आगत्य पुष्पाणां चौर्यं कर्तुं तत्र उद्याने आगतवान्। किन्तु अहो दुर्भाग्यवशात् तत्र निर्माल्यकारणात् तस्य अदृश्यरूपं गत्वा सः सर्वैः दृश्यते। तदा सः भगवन्तं प्रार्थयति ईश्वरं, हे भगवन् शिव, अहं भवत्पूजार्थमेव पुष्पाणि अवचेतुम् अत्र आगतवान्। अद्य प्रातः अवश्यम् उद्यानपालाः मां निगृह्य गृहीत्वा राज्ञः पुरतः स्थापयिष्यन्ति, राजा मां दण्डयिष्यति, किं करणीयमिति सः प्रार्थनया तत्र महिम्नस्तोत्रं रचितवान् इति एका कथा किंवदन्ती श्रूयते। तत्र तस्यैव श्लोकानां समूहः, तत्र महिम्नस्तोत्रं 240 स्तोत्राणां तत्र स्तोत्रे श्लोकाः सन्ति इति अहं मन्ये। तत्र अनेके श्लोकाः सन्ति, यथा सुरवरतरुशाखा मेदिनी पत्रमुर्वी, हे भगवन् तव महिमानं रचयितुं कोऽपि समर्थः नास्ति इत्यपि वदति। एवं नृणामेको गम्य स्वमसि शरणं पयसाम् अर्णवैव इति सः भगवन्तं बहु भङ्गिभिः तत्र स्तवनं करोति, स्तुतिं करोति। स्तुत्या प्रसन्नः शङ्करः तम् अदृश्यरूपेण गुप्तरूपेण तत्रतः नीत्वा पुनः कुबेरस्य नगरं प्रति प्रेषयिष्यति। एवं तत्र शिवमहिम्नस्तोत्रं तेन पुष्पदन्तेन रचितं। तेनैव पुष्पदन्तेन गणेशमहिम्नस्तोत्रमपि संक्षिप्तं स्तोत्रं तत्र रचितं। तदपि वयं परिशीलयामः। श्रीगणेशमङ्गलाष्टकं, मङ्गलाष्टकानि वयं सर्वे पश्यामः। मङ्गलसमये शुभसन्दर्भेषु अस्माभिः 8 श्लोकाः तत्र पठ्यन्ते अस्माभिः। तत्र तेषु तान् वयं मङ्गलाष्टकानि इति वदामः। मङ्गलाष्टकश्लोकाः विवाहसमयेपि मङ्गलश्लोकाः तत्र पठ्यन्ते पण्डितैः, यथा गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कृष्णा भीमरथी च फल्गु सरयू श्रीगण्डकी गोमती कावेरी कपिला प्रयाग विरजा वेत्रावती इत्यादयो नद्य श्री हरिपाद पंकज भवः कुर्वन्तु वां मंगलम्। अनयोर्दम्पत्योः मंगलं भूयादिति आशंसया तत्र आशीर्वचन रूपेण सर्वे तत्र गायन्ति मंगलाष्टकानि। एवं श्री गणेश मंगलाष्टक स्तोत्रमपि अत्र दृश्यते। अन्ते क्षमा प्रार्थना, श्री एकदन्त प्रार्थना अपि तत्र दृश्यते। अद्य वयं परिशीलयामः, एकमप्येकं स्तोत्रं परिशीलयामः, पश्यामः।
शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्हिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। यदाहं अष्टम तत्र एंट्रेन्स् द्वितीयकक्षायाम् आसं मम मनसि एका शङ्का उत्पन्ना। तत्र नागाननः नाम कथं गणेशः भवितुमर्हति? नागः नाम सर्पः, नागाननः इति। तदा अहं गतवान् अस्माकं गुरून् उपगम्य, गुरुं श्रीरङ्गाचार्यवर्यं मन्ये, तान् अहं पृष्टवान्, श्रीमन्नागाननः गणेशः कथं भवितुमर्हति इति। तदा तैरुक्तं नागः नाम नागाननः, नागा नाम तत्र दिङ्नागाः, नागः नाम गजः अपि, गजार्थः विद्यते, गजमपि नागः नागशब्देन आहूयन्ते, अतः नागाननः नाम गजाननः एव इति तैः मम शङ्कायाः समाधानं दत्तवन्तः। तस्मिन् समये मम मदीयं वयः केवलं 13 वर्षाणि एव आसीत् वेदपाठशालायां। तथा नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तार्तिनाशन पराय गणेश्वराय सर्वेश्वराय शुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्त प्रसन्न वरदाय नमो नमस्ते। नमस्ते ब्रह्मरूपाय विष्णुरूपाय ते नमः। नमस्ते रुद्ररूपाय करिरूपाय ते नमः। विश्वरूपस्वरूपाय नमस्ते ब्रह्मचारिणे। अयं ब्रह्मचारिणे शब्दः, गणेशः ब्रह्मचारी इति तत्र अष्टोत्तरशतनामसु ब्रह्मचारिणे नमः इति नाम आयाति। तथैव तस्य विवाहः अपि अभवत् इति गणेशपुराणे वर्तते। यथा सिद्धिबुद्धि इति तस्य पत्न्यौ तेभ्यः शुभलाभमिति पुत्रद्वयमपि जातमिति तत्र पुराणेपि आगच्छति, पुराणस्य वचनम्। एवं विश्वरूपस्वरूपाय नमस्ते ब्रह्मचारिणे, भक्तप्रियाय देवाय नमस्तुभ्यं विनायक, लंबोदर नमस्तुभ्यं सततं मोदकप्रिय, निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा इति अगजानन पद्मार्कं गजाननम् अहर्निशम् अनेकदं तं भक्तानाम् एकदन्तम् उपास्महे। वक्रतुण्ड महाकाय कोटिसूर्य समप्रभा अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। चतुर्भुजं महाकायं गजवक्त्रं शुभंकरं भक्तानां वरदं ध्यायेत् महागणपतिं विभुं। ये चतुर्भुजं नाम कस्मिन् युगे? अस्माकं पंचांगानुसारेण युगचतुष्टयं विद्यते, कृत त्रेता द्वापर कलि इति। चतुर्षु युगेषु गणेशः सर्वदा आसीत्, भविष्यति, यतोहि भगवतः सर्वदा तत्र स्थितिर्भवति। तस्य सः भगवान् कालत्रय अतीतः, भूतभविष्यत् वर्तमानकालानाम् अतीतः। अतएव गणपत्युपनिषदि उच्यते, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारे स्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरों। गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्च अन्त्यरूपं, बिन्दुरुत्तररूपं, नादः सन्धानं, संहिता सन्धिः, सैषा गणेश विद्या गणक ऋषिः। एवं गणपति अथर्वशीर्षे गणेशस्य स्तुतिः दृश्यते। तत्रापि एवमेव अस्ति। चतुर्भुजः, कृतयुगे सः अष्टभुजगणेश्वरः। अस्माकं मन्त्रपुर्यां गणेशस्य मूर्तिर्विद्यते दशवितस्तिमितं बृहदाकारकं गणेशविग्रहं तत्र विद्यते मन्त्रपुर्यां। तस्य गणेशस्य नाम अष्टभुजी गणेशः। अष्टसु भुजेषु हस्तेषु तत्र आयुधानि फलानि इत्यादीनि तत्र सन्ति। अस्माकं गणेशस्य हस्ते तु एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं धारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजम् इति चतुर्भुजगणपतिः द्वापरयुगे भवति। कलियुगे तु केवलं द्विभुजगणपतिः।
एवं त्रेतायुगे षड्भुजगणपतिः इति तत्र स्तुतिमध्ये मया अद्यैव दृष्टं। चतुर्भुजं महाकायं गजवक्त्रं शुभङ्करं। चतुर्भुजः नाम अस्मात् पूर्वं कलियुगात् पूर्वे यत् युगम् आसीत् द्वापरयुगं, तस्य युगस्य गणेशः एक एव, किन्तु एक युगानुसारेण युगधर्मानुसारेण तस्य भुजानां संख्यायां परिवर्तनं भवति इत्यपि ज्ञायते। सजयति सिन्धुरवदनो देवो यत्पादपङ्कजस्मरणं वासरमणिरिव तमसां राशीन्नाशयति विघ्नानां। गजाननाय महते प्रत्यूहतिमिरच्छिदे अपार करुणापूर तरंगितदृशे नमः। गजाननं भूतगणाधिसेवितं कपित्थजम्बूफलचारु भक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं। विघ्नेश्वरपादपङ्कजं नमामो वयं, नमामि अहम् इति। विघ्नेश्वरपादपङ्कजं किमर्थं नमामः? तत्र भोजप्रबन्धे भोजेन कृते चम्पूरामायणमहाकाव्ये भोजेनापि स्तुतिः कृता अस्य पादयोः। लक्ष्मीं तनोति नितरामितरानपेक्षमङ्घ्रिद्वयं निगमशाखिशिखा प्रवाळं हैरम्बमम्बुर्हडम्बरचौर्यनिघ्नं विघ्नाद्रिभेदशतधार दुरन्धरं नः इति। विघ्नाद्रिभेदशतधारं, विघ्नानाम् अद्रि पर्वतान् भेत्तुं तत्र शतधार इव इन्द्रस्य वज्रायुधमिव कर्म करोति इति। तस्य पादद्वयस्य स्तुतिम् एवं करोति राजा भोजः तत्र। एवं नमामि विघ्नेश्वर पादपङ्कजं त्वां विघ्नशत्रुदलनेति च सुन्दरेति भक्तप्रियेति सुखदेति फलप्रदेति विद्याप्रदेत्यघ अघहरेति च ये स्तुवन्ति तेभ्यो गणेश वरदो भव नित्यमेव। हे भगवन् गणेश, नित्यं वरदो भव। वरदः नाम यः वरं ददाति इति वरदः, जलं ददाति इति जलदः, वरं ददाति इति वरदः। एवं वरदो भव नित्यमेव हे गणेश इति गणेशवन्दनं करोति। अत्र स्तोत्रे स्तोत्रस्य कर्तुः नाम नास्ति, यतोहि एतानि सर्वाण्यपि अज्ञातकविभिः पूर्वकाले रचितानि सन्ति। ते तत्र स्थितान् श्लोकान् वयं स्वीकृतवन्तः। एवं कुत्रचित् आदिशङ्कराचार्यस्य कृतस्तोत्रेषु आदिशङ्कराचार्य नाम तत्र तु विद्यते। एवं नमामि सिद्धिविनायकम् इति। एकदन्तं शूर्पकर्णं गजवक्त्रं चतुर्भुजं पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकं। पाशम् अंकुशधरं देवम् एकदन्तम्, एकस्मिन् हस्ते दन्तं विद्यते। तत्र वयं सर्वे जानीमः चतुर्भुजगणेशस्य हस्तेषु आयुधानि विद्यन्ते। तत्र एकदन्तं चतुर्हस्तं पाशम् अंकुशधारिणम्, अंकुशमपि विद्यते। रदं नाम तत्र उत्पाटितं तत्र रदं तस्य स्वस्यैव रदं तत्र हस्ते विद्यते दन्तभागः। रदञ्च वरदहस्तं, चतुर्थं तु वरदहस्तं गणेशस्य। एतत् सर्वं द्वापरयुगस्य गणेशस्य लक्षणानि। एवं पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकं ध्यायेत् गजाननं देवं तप्तकाञ्चनसन्निभं चतुर्भुजं महाकायं सर्वाभरणभूषितं दन्ताक्षमाला परशुं पूर्णमोदकधारिणं मोदकासक्तशुण्डाग्रम् एकदन्तं विनायकम् इति। एवं तत्पश्चात् गणेशस्य प्रातस्मरणस्तोत्रं विद्यते। तस्मात् केवलं श्लोकचतुष्टयं विद्यते, तान् वयम् एकवारं शृणुमः। प्रातस्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायक वृन्दवन्द्यम्। शब्दवैचित्र्यं पश्यन्तु, शब्दाडम्बरं पश्यन्तु। तत्र भावपूर्णं वर्तते, तथैव शब्दैः कविः क्रीडितः। आखण्डलादिसुरनायक वृन्दवन्द्यं प्रातर्नमामि चतुराननवन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम्। इच्छानुकूलं वरं ददाति, यः यत् प्रार्थयति तं वरं सः ददाति। यतः तत्र फलश्रुत्यामपि भवत् आगच्छति स ब्रह्मभूयाय कल्पयेत् स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते
सायमधीयानो दिवसकृतं पापन्नाशेते प्रातरधीयानो रात्रिकृतं पापन्नाशेते सायं प्रातः प्रयुञ्जानः पापो अपापो भवति सर्वत्राधीयानो अपविघ्नो भवति धर्मार्थकाम्यमोक्षं च विन्दति इदमधर्मणशीर्षम् अशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत्। यदि सहस्रावर्तनं करोति कोऽपि तत्र सहस्रावर्तने भागं गृह्णाति यं यं काममधीते तं तं च सः साधयेत् इति। इच्छानुकूलमखिलं च वरं ददानं भगवान् गणेशः इच्छानुकूलं वरं ददाति विघ्नान् अपाकरोति। तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय। शिवयज्ञसूत्रं द्विरसनाधिपः द्विपः गजस्य अपरं नाम द्विपः इति। द्विभिः पिबति मुखेन पिबति नासिकया पिबति पिबति इति द्विपः इति गजस्य अपरं नाम। द्विरसना तस्य रसनाद्वयं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजामि अभयदं खलु भक्तशोकदावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य। तम् ईश्वरस्य सुतं विघ्ननायकं गणाधिपं भजे इति। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। श्लोकत्रयस्य पठनेन गणेशः साम्राज्यदो भवति। अतः सर्वैः प्रातस्मरणं गणेशस्य प्रातस्मरणे एतत् श्लोकत्रयम् अवश्यं पठनीयमिति। अन्तरायतिमिरोपशान्तये शान्तपावनमचिन्त्य वैभवं तं वरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः। अत्र क्रियापदं गुप्तं वर्तते। क्रियापदस्य ज्ञानम् आवश्यकं। मन्महे किमपि तुन्दिलं महः अन्तरायतिमिरोपशान्तये शान्तपावनमचिन्त्य वैभवं। तत्र अन्तरायं नाम विघ्नान् सः यथा प्रकाशः अन्धकारं दूरीकरोति तथा दूरीकरोति अयं गणेशः विघ्नान् इति तस्य भावः। एवं गणेशस्य सुप्रभातस्तुतिः प्रातः स्मरणीयं खलु। अतः तत् त्यक्त्वा गणेशस्य स्तुतिं पश्यामः। अथर्वशीर्षे कथमस्ति। ओम नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमो नमः इति गणेशस्य नामभिः। अनन्तरं गणेशनायक अष्टकं श्री गणनायक अष्टकम् इति 8 श्लोकाः तत्र विद्यन्ते। तान् वयं पश्यामः एकवारम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लंबोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जी कृष्णाजिनधरं नागयज्ञोपवीतिनम्। अत्र नागशब्दस्य अर्थः सर्पः एव। अत्र गजः न। गजं यज्ञोपवीतमिव न ध्रियते। अतः नागमेव अत्र सर्पमेव यज्ञोपवीतरूपेण धरति इति नागयज्ञोपवीतिनं बालेन्दुशकलं मौळौ वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं कामरूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकम्। मूषकोत्तममारुह्य देवासुरमहाहवे योद्धुकामं महावीरं वन्देऽहं गणनायकम्। यक्षकिन्नरगन्धर्वसिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम्। अंबिका हृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मत्तं वन्देऽहं गणनायकम्। सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम्। गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। यः अस्य स्तोत्रस्य पाठं करोति प्रत्यहं गणेशाष्टकमिदं पुण्यं यः पठेत् सततं नरः सर्वदा पठनीयम्। सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्।
धनार्थी धनं प्राप्नोति, विद्यार्थी विद्यां प्राप्नोति इति तस्य भावः। वन्दे गणेशं भुजगेन्द्रभूषणं समस्तभक्तालिकृतातितोषणं विश्वंभरा संस्थितलोकरक्षणं मदीयपापौघ तमस्सुपूषणं। तत्पश्चात् वर्तते गणेश पंचरत्नस्तोत्रं। मात्रा एम्.एस्. सुब्बलक्ष्मी महोदयया बहु समीचीनतया अत्र श्रावितं तथा गातं गानं कृतं। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरा वसन्तक पतंसकं विलासलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनायकं नमामि तं विनायकं। नते तरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्ववन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रगायति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। अष्टभूतिः अष्टसिद्धयः लभ्यन्ते। अणिमा महिमा गरिमा लक्ष्मा प्राप्तिः प्राकाम्यमीशत्वं वशित्वम् इत्यष्टसिद्धयः तस्य करतले भवन्ति इति आचार्येण शङ्करेण आदिशङ्कराचार्यवर्येण विरचिते गणेशपञ्चरत्नस्तोत्रे तत्र कथितम्। इदानीं वयं पश्यामः गणेश नामाष्टकस्तोत्रं। गणेश ग अ ण ए श अ गणेश इति षड्भिः वर्णैः गणेशपदस्य उत्पत्तिः। ज्ञानार्थवाचको गश्च ग इत्यक्षरं वर्तते। अस्य वर्णस्य अर्थः अयं ज्ञानार्थवाचकः। ज्ञानार्थवाचको गश्च णस्य निर्वाणवाचकः न निर्वाणवाचकः। तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम्। अनयोरीशं गणेशम् अहं प्रणमामि। एकशब्दः प्रधानार्थः एकशब्दः प्रधानार्थः दन्तश्च बलवाचकः। एकदन्तः इति वर्तते खलु अपरं नाम। तत्र एकदन्तः एकशब्दः प्रधानार्थः दन्तश्च बलवाचकः। दन्तेषु बलं विद्यते। पश्यन्तु बलं प्रधानं सर्वस्मात् एकदन्तं नमाम्यहम्। सर्वस्मात् बलमेव प्रधानं भवति खलु। तेलुगु भाषायाम् उच्यते कर्रौ न वाडिते बर्रे इति। अतः बलवान् एव तत्र समर्थः अस्मिन् संसारे जयति। एकशब्दः प्रधानार्थः दन्तश्च बलवाचकः बलं प्रधानं सर्वस्मात् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च हेरम्ब इति अपरं नाम। हेरम्ब हे इति दीनार्थवाचकः। दीनार्थवाचको हेश्च रम्भः पालकवाचकः। रम्भः नाम पालकः। यथा गोपालकः गां पालयति इति प्रजापालकः। पालकं दीनलोकानां हेरम्बं प्रणमाम्यहम्। किमर्थं कः हेरम्बः? दीनानां परिपालकः। दीनलोकानां परिपालकं हेरम्बम् अहं प्रणमामि इति अस्य अर्थः। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः। विघ्ननायकः इति विघ्ननायकः इत्यपरं नाम। विपत्तिवाचको विघ्नः
नायकः खण्डनार्तकः विपत्खण्डनकारं तं प्रणमे विघ्ननायकम्। विपत्खण्डनं यः करोति तं वयं प्रार्थयामः खलु। लम्बोदरः अयं। लम्बोदरशब्दस्य अर्थं वदति विष्णुदत्तैस्य नैवेद्यैर्यस्य लम्बं पुरोदरं पित्रा दत्तैस्य विविधैर्वन्दे लम्बोदरं च तम्। अनेकैः नैवेद्यैः तस्य उदरं पूर्यते इति लम्बोदरः सः। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ। शूर्पकर्णः इत्यपि अपरं नाम। शूर्पकर्णः, शूर्पं नाम तेलुगुभाषायां चाट इत्युच्यते। तस्य कर्णद्वयमपि शूर्पमिव शूर्पे इव भवतः। पित्रा दत्तैश्च शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ संसद्धौ ज्ञानरूपे च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादं मुनिना दत्तं यं मार्ध्निपुष्पकं तद्गजेन्द्रमुखं कान्तं गजवक्त्रं नमाम्यहम्। गजवक्त्रः, गजस्य वक्त्रं यस्य सः गजवक्त्रः भवति। गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं। गुहाग्रजः स्कन्दस्य भ्राता, कुमारस्वामिनः ज्येष्ठभ्राता इति। वन्दे गुहा अग्रजं देवं सर्वदेव अग्रपूजितम्। गणनायकः खलु, सर्वदेवैः पूजां प्राप्नोति। अतः सर्वदेव अग्रपूजितं गणेशम् अहं नौमि इति। एतन्नाम अष्टकं स्तोत्रं नानार्थसहितं शुभं त्रिसन्ध्यं यः पठे नित्यं स सुखी सर्वतो जयी। केवलं नामोच्चारणेनैव पुण्यं लभ्यते। नाम्नः अर्थज्ञानेन अधिकं फलं तत्र लभ्यते इति भावः। ततो विघ्नाः पलायन्ते वैनतेयात् यथोरगाः। यथा वैनतेयं वीक्ष्य उरगाः पलायन्ते तथैव विघ्नाः अपि गणेशस्य नामस्मरणेन पलायन्ते इति। विघ्नानां पलायनं भवति इत्यस्य भावः। एवं ततो विघ्नाः पलायन्ते वैनतेयात् यथा उरगाः गणेश्वरप्रसादेन महाज्ञानी भवेत् ध्रुवम्। ध्रुवं नाम ऋतम् अवश्यं भवति इति, सत्यमिति वक्तव्यं। गणेशस्य प्रसादेन, गणेश्वरप्रसादेन महाज्ञानी भविष्यति कः? नरः। एवं एतेषां स्तोत्राणां पठनेन लाभः कः? तर्हि भगवतः ध्यानेन यं काममधीते वयं यत् कामनया वयं यं कार्यं कुर्मः तस्य कार्यस्य फलम् अवश्यं लभ्यते इति अस्माभिः अवगन्तव्यं। यथा पुत्रार्थी लभते पुत्रं। पुत्रार्थी यः पुत्रं कामयते सः पुत्रार्थी। पुत्रार्थी पुत्रं प्राप्नोति, सत्सन्तानं प्राप्नोति, कुलदीपकं प्राप्नोति। भार्यार्थी कुशलां स्त्रियं। भार्यार्थी जनः कुशलिनीं भार्यां प्राप्नोति इत्यस्य भावः। कुशलिनी नाम भार्यापि कीदृशी भार्या भवेत्? प्रिया च भार्या प्रियवादिन्यस्य इति तत्र महाभारते एकत्र आगच्छति। संसारे, अस्मिन् संसारे केवलं 6 सुखानि भवन्ति इति विदुरः धृतराष्ट्रं प्रति उद्बोधयति विदुरनीतौ। तत्र भूलोके यानि 6 सुखानि सन्ति तेषां तत्र उल्लेखः तत्र क्रियते। अर्धागमो नित्यमरोगिता च प्रिया च भार्या प्रियवादिन्यस्य वश्यश्च पुत्रो अर्थकरी च विद्या षड्जीवलोकस्य सुखानि राजन्। हे राजन् धृतराष्ट्र, अस्मिन् संसारे केवलं 6 सुखानि सन्ति। तानि सन्ति अर्थागमः, नित्यम् अरोगिता, प्रिया भार्या, प्रियवादिनी भार्या, वश्यश्च पुत्रः, अर्थकरी च विद्या। वयं यां विद्यां गृह्णीमः तया अस्माकं कृते अवश्यं लाभः भवेदिति। तेलुगु भाषायाम् उच्यते మొక్కలు చదువుతాడు లెక్కల ఉద్యోగం వస్తుంది, तेन कष्टम् अनुभूयते। अतः या विद्या अस्माभिः अधीता तया विद्यया अस्माभिः किमपि कर्तुं शक्यते। तत्र भगवतः अनुग्रहः अपि तत्रैव भवति।
पुत्रार्थी लभते पुत्रं भार्यार्थी कुशलां स्त्रियं कुशलिनीं भार्यां तत्र प्राप्नोति जनः। महाजडः कवि इन्द्रश्च जडः कवीन्द्रो भवति। यथा एकत्र उक्तं खलु पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। तत्र श्लोके यदुक्तं तादृश तानि तत्र ते लाभाः तत्र सम्भविष्यन्ति इति। महाजडः कवि इन्द्रश्च जडः जडमतिरपि कवीन्द्रो भवितुमर्हति गणेशस्य प्रसादेन। विद्यावांश्च भवेत् ध्रुवं जडमतिरपि कवीन्द्रः विद्यावांश्च भवति इति ब्रह्मवैवर्तपुराणे गणपतिखण्डे श्री गणेश नाम अष्टकस्तोत्रं तत्र दृश्यते। तस्मात् उद्धृत्य अत्र गणेशस्तोत्रावल्यां स्थापितं गीता प्रेस् गोरख्पुर द्वारा। तस्मात् अद्य स्तोत्रषट्कम् अस्माभिः चर्चितम्। अत्र यदि अयम् अवकाशः मत्कृते दत्तवद्भ्यः संस्कृतभारत्याः अध्यक्षवर्येभ्यः एवं विद्वत्परिषदः विद्वद्भ्यः सर्वेभ्यः एवं सञ्चालकवर्याय नमुडूरु आनन्दकुमाराय च अन्येभ्यः ये श्रद्धया शृण्वन्ति तेषां आशीर्वादापेक्षया अहम् अपेक्षां कुर्वन् विरमामि। दोषाः क्षन्तव्याः। नमस्ते। सत्यनारायणः रङ्गी। महोदय धन्यवादाः। भवानेव सर्वम् अत्र विद्वत्परिषदि अतः अस्तु धन्यवादाः। अत्र प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुमः खलु? आम्। अस्तु इदानीं प्रश्नोत्तरकालांशः कृपया आगच्छन्तु। प्रथमं शशि महोदय शशिधरः। नमस्कारः महोदय। अमेरिका देशात् मेरील्याण्ड्तः वर्जीनिया राज्ये इदानीं तु अहं इदानीं तु अहं न्यूजर्सी राज्ये अस्मि। मम सहोदर्याः गृहे अस्मि। मे मासे तत्र अहम् आगच्छन् अस्मि पुनः 10 दिनानां कृते। अवश्यं महोदय मिलावः, पुनर्मिलावः। अवश्यं महोदय। धन्यवादः, अनेके धन्यवादाः महोदय। नमस्कारः। यत् भवता उक्तं पुस्तकस्य विषये पुनः एकवारं पुस्तकस्य नाम उच्यतां महोदय। कस्य पुस्तकस्य? महालक्ष्मी स्तोत्राणां पुस्तकस्य वा? स्तोत्राणां पुस्तकस्य। महालक्ष्म्याः स्तोत्राणि सन्ति अस्मिन् पुस्तके। अस्य पुस्तकस्य विवरणम् अहं तत्र स्थापयिष्यामि एकवारं। तस्य पुस्तकस्य नाम अस्ति श्रीमन्नारायणि नमोस्तुते महालक्ष्मी स्तुतिमञ्जरी। पुस्तकस्य प्राप्तिस्थानं फोन नंबर अत्र स्थाप्यते। एतद् एकवारं नोट कुर्वन्तु। 040 लिखतु एकवारं यदि पेन् वर्तते चेत्। इदानीं मम समीपे नास्ति, परन्तु नास्ति। अहम् अनन्तरं मेसेज् रूपेण प्रेषयिष्यामि। तैः दम्पती नाम अपि अत्र स्थितं खलु। श्रीमती चेरु लक्ष्मी महोदया एवं चेरु काशी विश्वनाथ महोदयः। तैः अस्य पुस्तकस्य सङ्कलनं कृतं। बृहदाकारकं पुस्तकं। तत् 400 रूप्यकाणां पुस्तकं मया तस्मिन्नेव दिने शीघ्रं क्रीतं 20 वर्षेभ्यः प्राक्। अस्तु महोदय, धन्यवादः। अस्तु, मुद्रणस्य पुनः वदन्तु महोदय। श्रीमन्नारायणि नमोस्तुते। दूरवाणी संख्या वा अत्र अस्ति। आम्। 040 2705 7766। अस्तु, अत्र चाट् बाक्स् मध्ये अहं स्थापयन्तु। श्रीमन्नारायणि नमोस्तुते। ग्रन्थस्य संग्रहीतुः नाम चेरु काशी विश्वनाथं महोदयाः। सम्पादकः चेरु काशी विश्वनाथं महोदयः। इदानीं न सन्ति ते। न सन्ति वा? ओ, न सन्ति गताः। काशी विश्वनाथं महाशयाः ते
तैः लक्ष्मीनरसिंहस्य विषयेपि एतादृशः बृहत् ग्रन्थः सम्पादितः वर्तते। अहो भाग्यम्। लक्ष्मी एवञ्च इदानीं यद् भवद्भिः दर्शितं तत् एवञ्च नृसिंहस्यापि एतादृशः एव बृहत् ग्रन्थः प्रकाशितः तैः। महान् उपकारः जातः देशस्य। यतोहि उपकारः। लक्ष्म्याः स्तोत्राणि सर्वाणि एकत्र स्थापितानि, तत्र 500 स्तोत्राणि सन्ति इति सत्यं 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 तादृशः एव ग्रन्थः लक्ष्मी नृसिंहस्वामिनः अपि। भ्रातः सर्वे श्वः विश्वावसु आरम्भः भवति इति वदन्ति। विश्वावसु इत्यस्य विषये बहवः बहुविधं व्याख्यानं कुर्वन्ति। एकवारं वदतु न, विश्वावसु इति कः? सः एकः गन्धर्वः इति मया श्रुतं। विश्वावसु नाम एकः गन्धर्वः, तस्य नाम्ना अयं वत्सरः समाचर्यते। अस्मिन् वर्षे श्वः विश्वावसु नाम संवत्सरे रविवासरे विश्वावसुर आरभ्यते, अतः रविः अस्य वर्षस्य राजा भवति। ओहो। यस्मिन् वर्षे यस्मिन् दिने उगादि पर्व भवति तस्य दिनस्य अधिपतिरेव तस्य वर्षस्य राजा भवति। गतवर्षे मंगलवासरे उगादिरासीत्, अतः अंगारकः राजा आसीत्। अस्मिन् वर्षे रविवासरे उगादि पर्व भविष्यति इति वक्तुं शक्यते श्वः। अतः श्वः रविवासरः, अतः अस्य वर्षस्य ग्रहनायकः राजा रविरेव इति। उत्तमम् उत्तमं। सर्वेषां कृते मङ्गलं भवतु। विश्वावसु नाम संवत्सरस्य शुभाशयाः। आरम्भात् पूर्वमेव पञ्चाङ्गस्य श्रवणं जातम्। कृपया महोदयाः सर्वे भवन्तः आगताः वा? न मया दृष्टम्। शृण्वन् अस्मि, केवलं अहं श्रोता अस्मि। शुकरटनं कुर्वन् गतवान्, अग्रे गतवान्। अत्र गणेशस्तुतिमञ्जरी इति मधुनेनि वेङ्कटरमणशर्मणा सम्पादितः एकः तत्र ग्रन्थः विद्यते। गीताप्रेस् गोरख्पूर् द्वारा प्रकाशितम् एतत्। तस्मात् स्तोत्रषट्कं स्वीकृत्य अद्य किञ्चित् स्तोत्रपाठः मया कृतः। सम्यक् वर्तते। सर्वे चिन्तयन्ति श्रीमन्, केवलं प्रति तृतीय चतुर्थ शनिवासरेषु यः कोऽपि पण्डितः अत्र आगत्य स्वनाम दातुं शक्नुवन्ति, नमुडूरु आनन्दकुमाराय अथवा मत्कृते वा कस्मै अपि दत्वा तत्र भाषणं कर्तुं शक्नुवन्ति। यतोहि प्रथमशनिवासरे गीतापाठः भवति डाक्टर् पेन्ना मधुसूदन वर्येण। एवं द्वितीय शनिवासरे रघुवंशमहाकाव्यस्य पाठः ब्रह्मश्री नीलकण्ठं वर्येण, आचार्य ब्रह्मश्री नीलकण्ठं महोदयेन भविष्यति। तृतीय शनिवासरे स्तोत्रपाठः भवति। प्रति शनिवासरे रङ्गिसत्यानारायण एव मास्तु, अन्ये अपि अत्र अग्रे आगत्य आगन्तुं शक्नुवन्ति इति। तृतीय शनिवासरे स्तोत्रपाठः, चतुर्थ शनिवासरे प्रकीर्णानि व्याकरणपाठः, किमपि नूतनं पाठं तत्र पाठयितुं शक्नुवन्ति। पण्डिताः सर्वे अग्रे आगच्छन्तु, विद्वत् परिषदि स्वीयं योगदानमपि तत्र यच्छन्तु इति प्रार्थयन् विरमामि। इदानीं अद्य चतुर्थः शनिवासरः किल, आगामिनि शनिवासरे गीता पाठनं भवति। शनिवासरे गीता पाठनं न भवति, मध्ये चतुर्थं विद्यते तत्। आनन्दकुमार, अद्य तृतीयं स्तोत्रपाठः। अस्य मासस्य मार्च् मासस्य अन्तिमः शनिवासरः किल। तथा न गच्छामः। प्रति शनिवासरम् एकैकस्य भवतु इति। एकस्मिन् शनिवासरे पेन्ना मधुसूदन वर्यस्य, द्वितीये भवतः, तृतीये स्तोत्रकाव्यानां, चतुर्थे व्याकरणपाठः इति अस्माभिः स्थापितं। प्रतिमासे चत्वारः न आगच्छन्ति, कदाचित् 5 अपि आगच्छन्ति, अतः किञ्चित् भेदो भवति। इदानीं श्वः तु, अद्य तु तृतीयः व्याख्यानमालायां तृतीयं प्रवचनं जातं। चतुर्थं प्रवचनम् आगामि चतुर्थ शनिवासरम् इति वयं भावयामः। तदा गतमासे तु बालमुकुन्द शर्मणः व्याख्यानमासीत् तस्मिन् दिने। रङ्गमहोदय प्रणतयः श्रीमन्, एकक्षणं। नगशब्दस्य गजार्थः गजवाचित्वम् उक्तं, तत् कथमिति जानाति वा भवान्? नगं नाम न गच्छति इति नगः पर्वतः। अत्र नागः, दिङ्नागः, नागः नाम गजः। नागः इत्युक्ते सर्पः इत्यपि अर्थः अस्ति। नागः इत्यस्य सर्पः इति अर्थो भवति। तस्य किञ्चित् करेणुका दिङ्नागाः इति जानामि, शृणोतु पदम्।
न गच्छति इति उक्तवान् किल, न गच्छति इति नगः इत्युक्ते पर्वतः भवति, वृक्षः अपि भवति। आम्, नगः अत्र यद्यत् न गच्छति तत्र नगः। नगे जाताः नागाः इत्युक्ते सर्पाः अपि भवन्ति। नगे जाताः, नगे इत्युक्ते पर्वते, पर्वते जाताः जाताः नगाः इत्युक्ते यथा गजाः भवन्ति सर्पाः अपि भवन्ति। ये जन्म स्वीकुर्वन्ति, यतोहि तत्र रूढ्यर्थमेव स्वीकर्तव्यं। पङ्कजं नाम पङ्के जायते इति पङ्कजम्। एवं द्विः पिबति, इत्यपेक्षया द्वाभ्यां पिबति इति स्वीकरोतु। आम्, द्वाभ्यां पिबति, नासिकया मुखेन च। द्विपः, द्विः इत्युक्ते अन्यः भवति, द्वयोः, द्वयोः इति नास्ति, द्वाभ्यां पिबति इति। द्वाभ्यां पिबति। तदेव किल भवद्भिः उक्तं द्वाभ्यां पिबति इति द्विपः इति। आम्, नासिकया मुखेन च पिबति इति द्विः पिबति इति उक्तवन्तः भोः। द्विपः, द्विपः इत्युक्तं। द्विपः इत्युक्ते द्विः पिबति इति न, द्वाभ्यां पिबति। द्वाभ्यां पिबति, द्वाभ्यां पिबति। पश्चात् मया उक्तं नासिकया मुखेन च इति। आमां सत्यं, नासिकया मुखे चेत् द्विः इति पदस्य अर्थः अन्यः भवति। न, द्वाभ्याम् एव। उत्तमं, धन्योऽस्मि। पुनः मिलामः। हा, आगामि शनिवासरे पुनर्मिलामः। यः कोऽपि पण्डितः। महोदय, एकतामन्त्रस्य शान्तिमन्त्रस्य वा पठनं भवेत्। अस्तु, कुर्वन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। धन्यवादाः। आगामि शनिवासरे पण्डिताः सर्वे आगामि शनिवासरस्य कृते यः कोऽपि अग्रे आगच्छन्तु, किञ्चित् अस्माकं सहयोगं यच्छन्तु। भवतामपि श्रोतुम् अस्माकम् अवकाशः प्रदीयते चेत् वयं भाग्यवन्तः भवेम। ये पण्डिताः अत्र इदानीं शृण्वन्ति, तेषु यः कोऽपि आगत्य आगामि शनिवासरे 45 निमेषपर्यन्तं व्याख्यानमालायां स्वीयं प्रवचनं दातुम् अर्हन्ति। वयं सर्वे कृतार्थाः भवेम इति वयं सविनयं सादरं सानन्दं सप्रश्रयं प्रार्थयामहे। नमस्कारः। నమస్కారः. మీ లలితాదిత్య గారి సాహిత్య శతావధానంలో మీరు 2 శతావధానాల్లో కూడా ప్రస్తుత ప్రసంగం చేశారు. శృంగేరిలోను భాగ్యనగరంలో చాలా శతావధానాల్లో కూడా చేశానండి. అన్ని అష్టావధానాలు 2 శతావధానాల్లో చేశాను. చాలా బాగున్నది. చాలా ప్రణామం. మీ పేరండి? మీ గురించి? నా పేరు బొగ్గవరపు శ్రీనివాసరావు. బొగ్గవరపు శ్రీనివాసరావు. ఓ, धन्योऽस्मि। यतोहि किं भवन्तम् अवगन्तुमिच्छामि, किं भवन्तम् अवगच्छामि इति शाकुन्तलवाक्यं। किं भवतीम् अवगच्छामि इति तत्र पृच्छति। भवतु। बొగ్గవరపు శ్రీనివాసరావు महोदय, नमस्कारः। मिलामः। अस्तु, स्वस्ति। स्वस्ति। आगामि शनिवासरे पुनर्मिलामः। धन्यवादाः। धन्योऽस्मि।